तृतीयं पुष्पपिण्डकं तदवकं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता हरि ओम् द्वादशेतानि नामानि त्रिदशा प्रभेदनञ्चविघ्नभयदस्य सर्वसिद्धिपरम्परा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् अमृताभिषेकोऽस्तु अमृताभिषेकः एक चमच जल चढ़ाओ अमृताभिषेकांजय હવે બહેનો છે કલશ લઈ લો, ભાઈઓ છે એ ગણપતિ ભગવાનને લઈ લો અને સારીથી સ્નાન કરાવો.